ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहं देवीप्रसाद त्रिपाठी लालबहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वास्तुशास्त्र विभागे अध्यक्षरूपेण कार्यं करोमि। अद्य वास्तुशास्त्रस्य मूलभूत अवयवाः के सन्ति एतेषां सन्दर्भे अत्र वयं पठिष्यामः। वास्तुशास्त्रं वास्तविकरूपेण वेदस्य उपाङ्गत्वेन वर्तते। अथर्ववेदस्य उपवेदः वास्तुशास्त्रम् अस्ति। वास्तुशास्त्रस्य आदौ त्रयः विभागाः आसन्। प्रथमः स्थापत्यं, द्वितीयं शिल्पं, तृतीयं चित्रं। स्थापत्ये सर्वेषां भवनानां सर्वेषां निर्माणकार्याणां स्थापनाः यः विचारः भवति। शिल्पशास्त्रं मूर्तिशास्त्रम् अस्ति। प्रायः पाषाणमूर्तिः, पाषाणशिल्पं कथं भवति? धातुशिल्पं, धातोपि स्वर्णकारद्वारा निर्मितशिल्पं, रजतद्वारा निर्मितशिल्पं, कांस्यद्वारा निर्मितशिल्पं, काष्ठद्वारा निर्मितशिल्पम्। अनन्तरं चित्रस्य स्थानं वास्तुशास्त्रे आगच्छति। भवनेषु केषां चित्राणां समायोजनं स्यात्, केषां चित्राणां समायोजनं न स्यात् इत्यस्मिन् सन्दर्भेऽपि वास्तुशास्त्रे बहवः विचाराः उपलभ्यन्ते। सम्प्रति समाजे प्रसङ्गेऽस्मिन् बहवः विचाराः एतादृशाः दृश्यन्ते, ते सम्प्रति समाजे उपयुक्ताः न सन्ति। सर्वे जानन्त्येव वास्तुशास्त्रानुसारं गृहे कस्य चित्रस्य स्थानं भवति, कस्य चित्रस्य स्थानं न भवति इति विस्तृतं वर्णनं मिलति। प्रायः वास्तुशास्त्रस्य बहुषु ग्रन्थेषु एतादृशं वर्णनं समुपलभ्यते। वास्तुशास्त्रस्य मानकग्रन्थेषु सर्वाधिकं वर्णनं सम्राङ्गणसूत्रधारे शिल्परत्ने विद्यते। पुराणेषु मत्स्यपुराणे, विष्णुधर्मोत्तरपुराणे चित्र व चित्राणां वर्णनं बहुषु स्थलेषु उपलभ्यते। सम्राङ्गणसूत्रधारेः योज्यायोज्य रूपेण तत्र वर्णनं विद्यते, केषां चित्राणां समायोजनं गृहे स्यात् व केषां चित्राणां समायोजनं गृहे न स्यात् इत्यस्मिन् विषये तत्र विस्तृतं वर्णनं प्राप्यते। सम्प्रति अत्र संस्कृतसाहित्ये वास्तुकलाविषयकाणि त्रीणि शास्त्राणि सन्ति। स्थापत्यकला, शिल्पकला, शिल्पशास्त्रं वा चित्रकला, चित्रशास्त्रं वा। वास्तुशास्त्रस्य आचार्यः शिल्पशास्त्रं वास्तुशास्त्रस्य पर्यायरूपेण स्वीकुर्वन्ति, परन्तु केचन आचार्याः वास्तुशास्त्रं शिल्पशास्त्रान्तर्भूतं मन्यन्ते। दशमविक्रमशताब्द्यां लिखितः भूपते धाराधिपस्य भोजराजस्य सम्राङ्गणसूत्रधारनाम्नी कृतिम् अवलोक्य ज्ञानं भवति यत् शिल्पचित्रशास्त्रे वास्तुशास्त्रान्तर्गतमेव विभाव्यते। एतेनैव वास्तुशास्त्रस्य व्यापकं क्षेत्रं संगच्छते। प्रायः वास्तुशास्त्रं गृहनिर्माणविषयकं शास्त्रम् अस्ति, परम् अत्र गृहनिर्माणेषु देवालयनिर्माणम् अपि आगच्छति। देवालयनिर्माणं तु प्रतिमानिर्माणसदृशं भवति, यतोहि प्रासादेषु प्रतिमानिर्माणम् एकं मूर्धन्यं कर्म विद्यते वर्तते च। अतः प्रतिमानिर्माणमेव अत्र शिल्पशास्त्रम् अस्ति। प्रासादेषु गृहेषु च चित्रालेखनमपि भवति, अतः शिल्पं चित्रं च वास्तुशास्त्रान्तर्गतमेव आचार्याः स्वीकुर्वन्ति। अनेन सम्राङ्गणसूत्र
धारकारेण प्राधान्येन वास्तुशास्त्रस्य त्रयो विभागाः स्वीकृताः। प्रथमं स्थापत्यं यत्र भवननिर्माणं भवति, भवनेषु जनभवनं, राजभवनं, देवभवनं चागच्छन्ति। द्वितीयं शिल्पं यत्र पाषाणधातुकाष्ठमृदादिभिः प्रतिमादिनिर्माणं भवति, तथा च तृतीयं चित्रम् आलेख्यं चेति यत्र चित्राणां निर्माणं भवति तत् चित्रशास्त्रम् अस्ति। स्थापत्यस्य अङ्गानि कानि कानि सन्ति इत्यस्मिन् सन्दर्भे सम्राङ्गणसूत्रे वर्णनं मिलति। प्राप्तेषु वास्तुशिल्पशास्त्रस्य ग्रन्थेषु सम्राङ्गणसूत्रधारं शिल्परत्नं च सम्पूर्णो वास्तुग्रन्थो स्तः। अत्र भवनानां, प्रतिमानां, चित्राणां च प्रतिपादनं बृहद्रूपेण वर्तते। अनयो ग्रन्थयोः पुर, दुर्ग, भवन, प्रासाद, प्रतिमा, चित्र, यंत्र, शयनासनानां स्थापत्यस्य अष्टाङ्गानां वर्णनं कृत्वा वास्तुशास्त्रमेव अस्माकं भारतीयस्थापत्यस्य अविकलां परम्परां पुष्णाति। सम्राङ्गणसूत्रधारस्य समकालिकः कृतिः अपराजितपृच्छापि अस्ति। एतत् समर्थनं करोति, परन्तु मानसारे भवनानां, विमानानां वा प्रतिमानां च वर्णनं मयानुसारं मिलति। एतेषाम् अनन्तरं वास्तुशास्त्रे सर्वाधिकरूपेण केषां वर्णनं प्राप्यते? मूलरूपेण पंचमहाभूतानां सम्मिश्रणम् अस्ति। पंचमहाभूतैः सह प्राकृतिकशक्तीनामपि अत्र समायोजनं कथं स्यात् इति वर्णनं वास्तुशास्त्रे बृहद्रूपेण मिलति। प्रायः वास्तुशास्त्रं केवलं पंचमहाभूतानामेव सम्मिश्रणं वा पंचमहाभूतानाम् उपयोगः वास्तुशास्त्रे कथं स्यात् इति वर्णनं मिलति। अस्माकं इयं सृष्टिः पंचभूतात्मिकः अस्ति। यथा मानवस्य शरीरं पंचमहाभूतानां सम्मिश्रणम् अस्ति, तथैव भूमौ कृतकार्यम् अपि पंचतत्त्वेषु आधारितं भवति। पृथिव्यां सूर्यकिरणानां प्रभावः, पृथिव्यां चुम्बकीयक्षेत्रं, वायूनां दिशः, तेषां प्रभावात् अनेकाः तथ्याः एतादृशाः सन्ति, येषां वास्तुशास्त्रदृष्ट्या विचारः आवश्यकोऽस्ति। प्रातः कालिकसूर्यकिरणानां प्रभावः मानवस्य कृते सर्वाधिकम् अनुकूलं भवति, परन्तु मध्याह्ने इयम् अनुकूलता न दृश्यते। चुम्बकीयक्षेत्रस्य परिज्ञानं कृत्वैव आचार्याः शयनकाले उत्तरस्यां दिशि शीर्षं न कर्तव्यम् इति निर्दिशन्ति। यतोहि चुम्बकीयक्षेत्रस्य सर्वाधिकं प्रभावो अस्माकं शरीरे पतति। वस्तुतः वास्तुपुरुषः पृथिव्यां चुम्बकीयशक्ते विभिन्नबलधाराणां जागृतं स्वरूपम् अस्ति। अस्य स्वरूपस्य सन्तुलने ग्रहाणां, नक्षत्राणां, वायूनां, जलतापादि प्राकृतिकशक्तीनां महत्वपूर्णा भूमिका अस्ति। अयं वास्तुपुरुषः चेतनायाः स्वरूपोऽस्ति। अस्यानुभूतिः भावनया भवति, न तु बुद्ध्या। पृथिव्या चेतनाम् आचार्यैः चेतनवास्तुरूपेण दृष्टं, तदेव तस्य पूजां कृत्वा भवननगराणां रचना तैः कृता। समग्रपृथिव्यां वास्तुपुरुषस्य एकं रूपं, तथा च व्यष्टिगतवास्तुपुरुषस्य एकम् अन्यद् रूपं भवति। अनेन बृहद्लघु वास्तुरूपाणां वर्णनेन द्योतितं भवति यत् यथा अस्माकं सम्पूर्णं शरीरम् एकं सजीवम् एककम् अस्ति, परन्तु अस्य निर्माणे येषां सूक्ष्मकोशिकानां योगदानम् अस्ति, ताः कोशिकाः अपि सजीव एकिकारूपे भवन्ति। एतेषां कोशिकानां प्रतिक्रिया एव समग्रशरीरस्य प्रतिक्रिया भवति। अत्र अस्य एकात्मभावस्य वास्तु प्राधान्यम् अस्ति। सर्वेषां ग्रहनक्षत्रादीनाम् ऊर्जाप्रभावै वास्तुरचना अनुकूला प्रतिकूला च भवति। अनेन वास्तुशास्त्रे समग्रबलधाराणाम् ऊर्जाप्रभावक्षेत्राणां च पूजनं
देवानां विभिन्नरूपेषु भवति। वास्तुशास्त्रे मूलविचारणीयबिन्दवः वास्तुशास्त्रस्य केचन बिन्दवः सन्ति येषां प्रयोगः वास्तुनिर्माणे सर्वत्र आवश्यकं भवति। विना एतेषां प्रयोगेण महती हानिः अपि भवितुं शक्यते। ते मूलभूतबिन्दवः सन्ति। वास्तुपदविन्यासः, वास्तुदिक्साधनं, मानप्रमाणविचारः, आयादिविचारः, पताकादिविचारः। वास्तुपदविन्यासः, वास्तुपदविन्यासम् एव वास्तुशास्त्रे वास्तुमण्डलं भवति। वास्तुनिर्माणात् पूर्वं या प्राक्कल्पना भवति सा एव वास्तुयोजना। वास्तुयोजना वास्तुपदविन्यासम् एव। स्थापत्ये अस्य स्थानं प्रथमं भवति, यतोहि भवननिर्माणस्य क्रियान्वितिः इतः एव प्रारभ्यते। प्राचीनभारतीयपरम्परायां वास्तुपुरुषस्य आधारपरिकल्पना वैदिकी दार्शनिकी आसीत्। अतः एव वास्तुपुरुषस्य परिकल्पनायां कलादर्शनयोः समन्वयः दृष्टिगोचरो भवति। कलात्मकदृष्ट्या वास्तुपदविन्यासम् एकमात्रं भवनयोजना अस्ति। दार्शनिकदृष्ट्या वास्तुपदविन्यासम् आवासीयभवने गृहनिवासिनां जीवनदर्शनं वर्तते। सामान्यतया वास्तुपदविन्यासस्य प्रक्रियायां भवननिर्माणात् पूर्वं निर्धारितक्षेत्रे वास्तुपुरुषस्य स्थापना कृत्वा एव निर्माणकार्यं भवति। निर्माणकार्ये 64, 81 शतपदादि मण्डलानां वास्तुपदरूपे विन्यासः एव वास्तुपदविन्यासोऽस्ति। अस्यां प्रक्रियायां पूर्वापरयाम्योत्तरलम्बरूपः 8 8 9 9 10 10 आदि रेखाभिः 49 64 81 कोष्टकानाम् एकम् एकं भिन्नं भिन्नं वर्गाकारक्षेत्रं निर्मितं भवति। यस्मिन् वर्गाकारक्षेत्रे यानि कोष्टकानि भवन्ति तेषां संज्ञा तथैव भवति यथा 49 पदवास्तुः, 64 पदवास्तुः, 81 पदवास्तुः, शतपदवास्त्वादयः। येषु सर्वेषु पदेषु 45 देवाः नाम विन्यासो भवति। ईशाने वास्तुपुरुषस्य शीर्षभागः भवति, तदेव नैऋत्ये पादौ भवतः। पदविन्यासेपि वर्गाकार आयताकारादि क्षेत्रेषु अधोमुख मानवाकृतिरचना भवति। अयं वास्तुपुरुषः स एवास्ति यः सृष्ट्यादि प्रक्रियायाम् आदौ दानवः आसीत्। तं गृहीत्वा अधोमुखं कृत्वा देवे तस्य प्रतिष्ठा वास्तुपुरुषरूपे कृता। नगर ग्राम राजप्रासादादि धार्मिककार्येषु 64 पदवास्तु, आवासीयगृहेषु 81 पदवास्तुः, कूप तडाग वनोद्यान जलाशयादि निर्माणकार्येषु 96 पदवास्तुः स्थापना भवति। यथा वास्तुरत्नावल्यां क्षेत्राकृति वास्तुरिहार्चनीयः त्वेकांशतो भागसहस्रयुक्तः साधारणोष्टाष्टपदोऽपि तेषु चेकाधिकाशीति पदस्तथैव। पुनः वास्तुराजवल्लभे वर्णनं मिलति। ग्रामे भूपतिमन्दिरे च नगरे पूज्यश्चतुष्षष्टिकै रेकाशीति पदे समस्तभवने जीर्णे नवाध्यंसकै प्रासादे तु शतांशकैश्च सकलै पूज्यस्तथा मण्डपे कूपे षण्णवचन्द्रभागसहिते वापि तडागे वने। वर्गाकारकोष्टकेषु अपेक्षितवास्तुचक्रस्य स्थापना कृत्वा वास्तुपुरुषमण्डलान्तर्गत स्थितदेवानां पूजनं भवति। विना पूजनेन कष्टानि उद्भवन्ति, यथा निर्माणे मन्दिराणाञ्च प्रवेशे त्रिविधेऽपि वा वास्तुपूजा तु कर्तव्या, यस्मात् ता कथयाम्यतः। एवं यः कुरुते सम्यग् वास्तुपूजां प्रयत्नतः आरोग्यं पुत्रपौत्रादि धनधान्यं लभेन्नरः। वास्तुपूजाम् अकृत्वा यः प्रविशेन्नवमन्दिरे
रोगानानान् विधान् क्लेशान् अश्नुते सर्वसंकटम्। यः पूजयेत् वास्तुमन्यद्भक्त्या न तस्य दुःखं भवति ह्य किंचित्। जीवत्यसो वर्षशतं सुखेन स्वर्गे नरः तिष्ठति कल्पमेकम्। वास्तुपूजा विहीनस्य सूत्रधारेर्विना तथा सप्तजन्म भवेत् कुष्ठी सकर्ता नरकं व्रजेत्। अनन्तरं दिक्साधनस्य वर्णनं। दिक्साधनं सर्वप्रथमं दिग्निर्धारणम् आवश्यकं भवति। वास्तु विना दिग्निर्धारणेन सम्यक् निर्माणकार्यं न भवितुं शक्यते। सर्वप्रथमं भूमिं समतलं कृत्वा मध्ये शङ्कु स्थापयेत्। तदा शङ्कुछाया दिग्निर्धारणं कर्तव्यं। प्रातःकाले शङ्कोच्छाया पश्चिमदिशि, सायङ्काले च पूर्वदिशि भवति। प्रसङ्गेऽस्मिन् प्रायः सर्वैराचार्यैः निगदितं दिग्निर्धारणं यथा गणेशदैवज्ञेन लिखितं। वृत्ते समभूतलगते तु केन्द्रस्थितशङ्कौ क्रमशो विशत्यपैतिः छायाग्रमिहा परा च पूर्वा ताभ्यां सिद्ध्यति मेरुदिक्चयाम्यः। दिग्निर्धारणविषये विश्वकर्मणा निगदितं यत् प्राचीं परीक्षयेत् सम्यक् सूर्यगत्यनुमानतः पृथ्वीतलस्थके शङ्कु मवटे स्थापयेत् क्रमात्। दिग्निर्धारणार्थं सर्वाधिकोपयुक्तः समयोऽस्ति मध्याह्नकालः। मध्याह्ने शङ्कोच्छायाः सदा याम्योत्तरा भवति। क्रान्ति अक्षांशयो भेदात् छाया उत्तरः याम्या च भवति। यदि क्रान्ति अक्षांशाः समा भवन्ति तदा तद्देशे तस्मिन् स्थाने वा छाया शून्या भवति। एकस्मिन्नेव गोले अक्षांशतः यदि क्रान्तिः न्यूना स्यात् तर्हि छाया उत्तरा भविष्यति। परन्तु यदि अक्षांशतः क्रांति अधिका स्यात् तर्हि छाया दक्षिणगा भवति। दक्षिणक्रांतौ उत्तरगोले छाया उत्तरा, उत्तरक्रांतौ दक्षिणगोले छाया सदा दक्षिणगा भवति इति। यथा दिनमानदले सप्ताङ्गुलछायाग्रतो हि यत् शङ्कुमूले नीयमानं सूत्रं स्यात् उत्तरादिशः। अधुना कंपास यंत्रेण दिग्ज्ञानं भवति, परन्तु अनेनापि दिग्मूढता भवितुं शक्यते। मध्याह्ने दिग्निर्धारणं यदि स्यात् तर्हि समीचीनं दिग्ज्ञानं भवति। दिग्ज्ञानानन्तरं वास्तुशास्त्रे मान परिमापविचारः भवति। वास्तुविन्यासे हस्तमापनक्रिया मौलिका आसीत्। वास्तुपदेषु निवेश्य भवनादीनां भवनेषु च प्रकोष्ठादीनां मानं प्रमाणं वा किं स्यात् इत्यस्यां प्रक्रियायां प्राचीनकालादेव हस्ताङ्गुलिप्रमाणानि प्रचलितानि सन्ति। सम्प्रति नगरेषु इयं प्रक्रिया परिवर्तिता दृश्यते। निर्माणात् पूर्वं मापदण्डस्य सम्यक् निर्धारणं यदि न स्यात् तर्हि प्राक्कल्पनानुरूपं भवनपुरादीनां निवेशः न भवितुं शक्नोति। अतः सर्वप्रथमं मापनमानदण्डस्य निर्धारणं करणीयम्। अस्माकं परिकल्पनायां वास्तुपदविन्यासं नितान्तम् अव्यक्तम् अस्ति। व्यक्तरूपे परिणताय मापनम् एका आवश्यक प्रक्रिया अस्ति। दार्शनिकदृष्ट्या कथितुं शक्यते यत् यथा निराकार ब्रह्म साकारशक्तेरभावेन सगुणेश्वरस्य रूपं न भवितुं शक्यते, तथैव अव्यक्तवास्तुम् अपि मापनक्रियया विना व्यक्तरूपे परिवर्तितं न भवितुं शक्यते। यथा माया दृश्यवतः जगतः मूलशक्तिरस्ति, तथैव मापनक्रियायाः अपि कस्यचित् वास्तुनः मूलाधारशक्तिः प्रतीयते। मापनक्रियायां विना कस्यापि वास्तुः पूर्णता नागच्छति। यथा मयेन उक्तं मानं धाम्नस्तु सम्पूर्णं जगत् सम्पूर्णतां भवेत्। सम्राङ्गणसूत्रधारानुसारं मापनक्रियायाः निश्चितमानदण्डानां परिमाणेनैव मन्दिरेषु स्थापिताः देवा पूज्यनाराः भवन्ति। यथा
प्रमाणे स्थापिता देवा पूजार्हाश्च भवन्ति ते। अर्थात बिना मान परिमापेन मंदिरेषु देवाः अपि पूजनार्हा न भवन्ति। यदि मंदिरस्य सम्यक् मापनं स्यात् वा तत्र मापन प्रक्रियायाः अनुपातः यदि सम्यक् स्यात् तत्र एव देवाः अपि पूजनीयाः भवन्ति। आयादि विचारः वास्तुशास्त्र दृष्ट्या आयादि साधन प्रक्रिया महत्वपूर्णा अस्ति। आयादि साधनम् अपि मापन प्रक्रियायाः मूलाधारे षडङ्ग माननामनः अंतर्हितम् अस्ति। तानि षडङ्गानि सन्ति आयः, व्ययः, अंशः, ऋक्षः, योनि, वार, तिथिश्च। मुहूर्त चिंतामणौ आयादि षड्वर्गाणां स्थाने आयादि नववर्गाणां परिकल्पना आचार्यैः कृता। मुख्यरूपेण आयस्य आवश्यकता द्वारस्थापनार्थं भवति। गृहस्य विस्तारेण दैर्घ्यमानं हतं कृत्वा गुणनफलं विभज्य शेषम् एव ध्वजादि आयु भवति। यथा विस्तारेण हतं दैर्घ्यं विभजेद् अष्टभिस्ततः यच्छेषं स भवेद् आयु ध्वजाध्यास्ते शुरष्टधा। आयानां नामानि सन्ति ध्वजो धूम्रो हरिस्वागो खरेभो वा यशोष्टमः पूर्वादि दिक्षु चाष्टानां ध्वजादीनाम् अवस्थितिः। एतेषां फलं क्रमेण भवति कीर्तिः, शोको, जयो, वैरं, धनं, निर्धनतां, सुखं, रोगश्चेति गृहारम्भे ध्वजादीनां फलं क्रमात्। अन्यस्मिन् प्रसंगे कश्चन आचार्यः कथयति ध्वजे बहुधनं प्रोक्तं धूम्रे चैव भ्रमं भवेत्, सिंहे च बिरला लक्ष्मी, श्वाने च कलहं भवेत्, धनं धान्यं वृषेश्चैव, खरेषु स्त्री विनाशनं, गजाख्ये पुत्रलाभश्च, ध्वांसे सर्वस्य शून्यता। ध्वजाये चतुर्दिक्षु, सिंहाये पूर्वोत्तर दक्षिण दिक्षु, गजाये पूर्व दक्षिण दिशो, गोआये पूर्व दिशि द्वारं करणीयम्। आय साधनार्थं पिंडस्य ज्ञानम् आवश्यकं भवति। पिंड साधनार्थं नक्षत्रस्य आवश्यकता भवति। गृहस्य कृते आर्द्रा, पुनर्वसु, पुष्य, आश्लेषः, मघा, पूर्वफाल्गुनी, शतविशा, पूर्वाभाद्रपदा, उत्तरभाद्रपदा शुभ नक्षत्राणि सन्ति। येषु नक्षत्रेषु तस्य नक्षत्रस्य चयनं करणीयं यस्य नाड़ी गृहपते नक्षत्र सदृशः न स्यात्। यदि गृहस्य गृहपते एका एव नाड़ी स्यात् तर्हि समीचीनं भवति। परन्तु गृहपते गृहस्य च नक्षत्रम् एकं कदापि न स्यात्। उभयोर्नक्षत्रैक्यं मृतिप्रदं भवति। अर्थात् यदि द्वयो नक्षत्रम् अर्थात् गृहपते गृहस्य यदि एकम् एव नक्षत्रं स्यात् तर्हि तत्र गृहपतेः मृत्युः अपि भवितुं शक्यते। यथोक्तं सेव्यसेवकयोश्चैव गृहतत् स्वामिनोरपि परस्परं मित्रयोश्च एका नाड़ी प्रशस्यते। एका नाड़ी प्रशस्ता भवति यथा विवाहेषु एका नाड़ी वर्जिता भवति। परन्तु सेवक सेवकयोर्मध्ये गृह गृहपतयोर्मध्ये परस्परं द्वयो मित्रयोर्मध्ये एका नाड़ी प्रशस्ता भवति। केवलं विवाहादि कार्येषु एका नाड़ी प्रशस्ता न भवति। तदेव आचार्येण लिखितम्। अनन्तरं पताकादि विचारः भवति। प्राचीन आचार्याणां धारणा आसीत् यत् कमपि निवेशं दृष्ट्वा एव ज्ञानं भवेत् यत् अस्मिन् किं कार्यं भवति। प्राचीन वास्तु शास्त्राचार्या इत्थंभूत लक्षणे इति मतं स्वीकृत्य एव कथयन्ति यत् कस्यापि पिण्डस्य वास्तु वा बाह्यस्वरूपं दृष्ट्वा एव तस्य मूलस्वरूपस्याभिज्ञः भवति। तथैव कस्यापि भवनस्य दर्शनेन तस्य ज्ञानं भवितव्यं यत् अयं शिक्षालयोऽस्ति, अयं शिवालयोऽस्ति इत्यादयः। एतादृशं ज्ञानम् एव वास्तुशास्त्रे पताकादि छन्दविचारो भवति। वास्तुनिवेशः निवेशः वास्तुशास्त्रस्य महत्वपूर्ण प्रक्रिया अस्ति। सम्राङ्गणसूत्रधारानुसारं निवेशपूर्णं वास्तुशास्त्रस्य समग्रमूलभूतसिद्धान्तानां
पालनम् अवश्यं करणीयं। निवेशस्यान्तर्गतं मुख्यकार्यं भवननिवेशः एव भवति। पुरस्यान्तर्गतं जनभवनानां राजभवनानां च विन्यासः कुत्र स्यात् इति विचारः प्रमुखरूपेण भवति। जनभवननिवेशे वास्तुशास्त्रस्य भवननिवेशप्रक्रियायाः अनुपालनं सामान्यरूपेण भवति, परन्तु राजभवने देवभवने च विशिष्टप्रक्रियायाः अनुपालनं भवति। भारतीयस्थापत्ये भवननिवेशः अष्टभागेषु विभक्तो वर्तते, यथा भूमिचयनं, विधा, भवनप्रकारः, भवनप्रतिकृतिः, विनियोजनं, द्रव्यं, चयविधिश्च, भवनाङ्गं, सज्जा, दोषाश्च। सर्वप्रथमं भूमिचयनं। भवनस्य कृते भूमिचयनं कथं भवति? विन्यासात् पूर्वं निवेशार्थं भूमिचयनं सर्वप्रथमं कर्तव्यं। भूमिचयने अनेका विधयः सन्ति। पंचमहाभूतानां तन्मात्रादिभिः भूमेः परीक्षणं भवति। आकाश, वायु, तेज, जल, पृथिवीनां तन्मात्रा क्रमशः शब्द, स्पर्श, रूप, रस, गन्धः सन्ति। पंच ज्ञानेन्द्रियभ्यः एतेषां तन्मात्राणां ज्ञानं भवति। अतः ज्ञानेन्द्रियैः भूमेः परीक्षणं सर्वप्रथमतया भवति। वर्णपरत्वे भूमिलक्षणानि सन्ति। वर्णः चक्षुन्द्रियविषयोऽस्ति, यथा शुभस्य शुभदा ज्ञेया, दशापापस्य चाधमः, शुक्ला मिश्ना च या भूमि ब्राह्मणी सा प्रकीर्तिता। क्षत्रिया रक्तमृत्ताश्च हरिद्वैश्या उदाहृतः। कृष्णा भूमि भवेत् शूद्रा चतुर्धा प्रकीर्तितः। पुनः वर्णपरत्वे भूमिलक्षणानि। श्वेता सस्ता द्विजेन्द्राणां, रक्ता भूमिर्महिर्भुजां, विषां पीता च शूद्राणां, कृष्णान्येषां विमिश्रितः। स्पर्शपरत्वे भूमिलक्षणानि। स्पर्श त्वक इन्द्रियस्य विषयोऽस्ति। ब्राह्मणी भूकुशोपेता, क्षत्रिया स्यात् शराङ्कुला, कुशका शकुला, वैश्यः, शूद्रा सर्वतृणाङ्कुला। गन्धपरत्वे भूमिलक्षणानि। गन्धा जिघ्राणेन्द्रिय विषयः। सुगन्धा ब्राह्मणी भूमि, रक्तगन्धा तु क्षत्रिया, मधुगन्धा भवेद् वैश्या, मध्यगन्धा च शूद्रिकः। रसपरत्वे भूमिलक्षणानि। रसः जिह्वेन्द्रिय विषयोऽस्ति। अम्ला भूमि भवेद् वैश्या, तिक्ता शूद्रा प्रकीर्तिता, मधुरा ब्राह्मणी भूमि, कषाया क्षत्रिया मतः। अष्टदिक्पलत्व विषयः चक्षुन्द्रिय विषयोऽस्ति। शम्भुकोणे प्लवा भूमिः, कर्तुश्रीसुखदायिनी, पूर्वप्लवा वृद्धिकरी, धनदातुत्तरप्लवा। मृत्युशोकप्रदा नित्यम्, आग्नेयी दक्षिणप्लवा, गृहक्षयकरी सा च भूमि या निरतिप्लवा। धनहानिकरी चैव कीर्तिदा वरुणप्लवा, वायुप्लवा तथा भूमि नित्यमुद्वेगकारिणी। आकारत्वेन भूमिः लक्षणं चक्षुन्द्रियविषयोऽस्ति। आयते सिद्धयः सर्वा, चतुरर्षे धनागमः, वृत्ते तु वृद्धिः स्यात्, भद्रं भद्रासने भवेत्, चक्रे दारिद्र्य इत्याहुः, विषये शोकलक्षणं, राजभीतिस्त्रिकोणे स्यात्, शकटे तु धनक्षयः, दण्डे पशुभयं प्राहुः, शूर्पे वासे गवां क्षयः, कूर्मे तु बन्धनं पीडा, धनुक्षेत्रे भयं महत्, कुम्भाकारे कुष्ठरोगो भवत्येवेन संशय, पवने नश्यन्ति नेत्रं, धनञ्च बहुक्षयो मृजे, एवं भूमि विचारं कृत्वा वासं नरः कुर्यात्। अनेन बहुभिः प्रकारे भूमेः परीक्षणं भवति। भूमेः परीक्षणं कृत्वैव नरः निवासं कुर्यात्। विना भूमिपरीक्षणं कृत्वा कुत्रापि गृहं न करणीयं वा गृहे निवासः न करणीयम् इति वास्तुशास्त्रे वर्णनं मिलति। भवनस्य विधा, भवनप्रकारो वा कीदृशः स्यात्? भवननिर्माणप्रकारेषु तिस्रः विधाः सन्ति। प्रथमं सामान्यजनानां कृते भवनं, द्वितीयं राजकीयजनानां कृते भवनं, तृतीयं देवभवनं मन्दिरं वा इति।
येषु अत्र सामान्यजनभवनस्य वर्णनं प्राचीने आचार्ये एव कृतं तच्चैवं तत्र वर्णनं मिलति। कीदृशं गृहं सामान्यजनानां स्यात् वा कस्मिन् दिशि कस्य निर्माणः स्यात् अतएव वर्णनं मिलति। ऐष्यानां देवतागेहं पूर्वस्यां स्नानमन्दिरम् आग्नेयां पाकसदनं दक्षिणे शयनं गृहं राक्षसे शस्त्रसदनं वारुण्यां भोजनालयं वायव्ये धान्यगेहं तु भण्डारागारमुत्तरे आग्नेयं पूर्वयोर्मध्ये दधिमन्थनमन्दिरम् अग्निप्रेतसयोर्मध्ये आज्यगेहं प्रशस्यते। याम्यनैऋतयोर्मध्ये पुरीसत्यागशरणं नैऋत्याम्बुपयोर्मध्ये विद्याभ्यासस्य मन्दिरं पश्चिमानलयोर्मध्ये रोदनार्थगृहं स्मृतं वायव्योत्तरयोर्मध्ये रतिगेहं प्रशस्यते। उत्तरे श्यानयोर्मध्ये औषधार्थं तु कारयेद्गृहं नैऋत्यां सूतिकागेहं नृपाणां भूतिमिच्छताम्। मुहूर्तचिन्तामणो दिग् अनुरोधेन अपि एवमेव वर्णनं मिलति। यथा स्नानाग्निपाकशयनास्त्रभुजश्च धान्य भण्डारदैवतगृहाणि च पूर्वतः स्युः तन्मध्यतस्तु मथनाज्यपुरीश विद्याभ्यासाख्यरोदनतौ सदत्सर्वधामम्। अर्थात पूर्वे स्नानमन्दिरम् अग्निकोणे पाकसदनं दक्षिणे शयनं नैऋत्ये स्नानागारः पश्चिमे भोजनस्य स्थानं वायव्ये धान्यगृहम् अन्नगृहं वा उत्तरे भण्डारकक्षा भण्डारगृहम् ईशाने पूजागृहम्। अनयोः द्वयोः मध्ये क्रमशः अर्थात पूर्व अग्निकोणयोर्मध्ये दधिमन्थनम् अग्निदक्षिणयोर्मध्ये आज्यगृहं दक्षिणनैऋतयोर्मध्ये पुरीसत्यागसदनं नैऋत्यपश्चिमयोर्मध्ये अध्ययनमन्दिरं वायव्यपश्चिमयोर्मध्ये कोपगृहं वायव्य उत्तरयोर्मध्ये रतिगृहम् उत्तर ईशानकोणयोर्मध्ये औषधिगृहम् औषधिकक्षः इति स्यात्। अनन्तरं गृहस्य प्रतिकृति कीदृशं स्यात्। शालाभिः भवनानां मुख्यतः चतस्रः प्रतिकृतयः भवन्ति। 1 2 3 चतुस्शालानां परस्परविन्यासै षड्शालतः 10 शाल यावत् भवनानां वर्णनं प्राचीनग्रन्थेषु मिलति। अनेन असंख्यानि गृहाणि भवन्ति। प्रत्येकं शाले कियन्मितानि भवनानि विनिर्मितानि भवन्तीति सम्राङ्गणसूत्रधारे वा अन्येषु ग्रन्थेषु विस्तृतं वर्णनं वास्तुशास्त्रस्य मानकग्रन्थेषु मिलति। भवनानां प्रतिकृतेः अनन्तरं विनियोजनं भवनविनियोजनं सम्प्रति बिल्डिङ्ग् बैलास् इति नाम्नः जनाः जानन्ति। कदा भवननिर्माणं स्यात् कस्मिन् भवने कति द्वाराणि भवेयुः कासु दिक्षु द्वाराणि स्युः भवननिवासभवने कति तलानि भवेयुः गवाक्षः कुत्र स्युः इत्यादयः विचारः विनियोजने भवति। अर्थात् गृहनिर्माणात् पूर्वं सर्वेषां कृते विनियोजनम् आवश्यकं भवति। विना विनियोजनेन गृहस्य निर्माणं न करणीयम्। अर्थात् गृहनिर्माणात् पूर्वं गृहस्य निर्माणस्य का व्यवस्था स्यात् इति विचारः सम्यक्तया करणीयः। द्रव्यं चयनविधिश्च भवननिर्माणे भवनस्य आवश्यकता कदा कति भविष्यति इति विचारं कृत्वा भित्तेः चयविधीनां विचारोऽपि अत्रैव भवति इति। गृहस्य कृते द्रव्यस्य विचारः चयविधिश्च विचारानन्तरं भवनाङ्गः कति अङ्गानि कानि अङ्गानि भवने स्युः इति विचारः करणीयः। सर्वप्रथमं भवनाङ्गेषु अलिन्दः पीठ द्वार स्तम्भ कुडय लेपनादीनां छाद्यादीनां निर्णयोऽपि अस्मिन्नेव विभागे भवति। अर्थात् भवनाङ्गनिर्माणविभागे केषां विचारः भवति अत्र वर्णनं मिलति वास्तुशास्त्रे अलिन्दस्य पीठस्य द्वारस्य स्तम्भस्य कुड्यः अर्थात् लेपनादीनां छाद्यादीनां निर्णयः
अस्मिन्नेव विभागे भवति। गृहस्य सज्जा कथं भवेत् इति प्रतिचित्रादिभिः अर्थात प्रकृतिचित्रादिभिः गृहद्वारसज्जादीनां विचारो अत्र भवति। गृहस्य सज्जा कथं स्यात्, द्वारस्य सज्जा कथं स्यात्, सज्जायां वास्तुशास्त्रे बहवः विचारा उपलभ्यन्ते। तथैव भवनेषु के दोषाः सन्ति इत्यस्मिन् प्रसङ्गेपि वर्णनं मिलति। अर्थात भवनस्य अन्ते दोषाणां वर्णनं प्राप्यते, भवनदोषाणां वर्णनं विशदरूपेण प्राप्यते। भवनदोषाणां बहवः श्रेण्यः सन्ति। प्रायः दोषज्ञानाय आचार्याः कथयन्ति यत् वास्तुशास्त्रस्य मूलप्रमाणानां विचारः सम्यक् स्यात्। सम्राङ्गणसूत्रधारे एकं गृहदोषप्रकरणमपि मिलति। तत्र बहवः दोषाः आचार्ये कथिताः, परन्तु तेषु अपि 22 प्रमुखदोषाः सन्ति। आचार्याणां मतम् अस्ति तत्र 22 दोषाः प्रमुखाः सन्ति। वेदांगेषु ज्योतिषशास्त्रस्य संहितास्कन्धे अस्य शास्त्रस्य चर्चा सर्वत्र मिलति। प्रायः सर्वप्रथमं वराहमिहिरस्य बृहत्संहितायां वास्तुशास्त्रस्य चर्चा तत्र वास्तुविद्याध्यायरूपेण मिलति। तस्मिन्नेव अध्याये तत्र आचार्येण प्रायः वास्तुशास्त्रस्य प्रमुखविषयाणां चर्चा सम्यक् रूपेण विहिता। अर्थात वास्तुशास्त्रं वास्तविकरूपेण अस्माकं कृते आवश्यकं भवति। गृहे यदि मानवः स्थितः भवति तस्मिन् गृहे गृहपतिः अपि स्थितः भवति। यथा मानवशरीरे जीवात्मा भवति तथैव गृहेपि गृहवास्तुः भवति। गृहवास्तुः सह मानवस्य सम्यक्तया यदि तारतम्यः भवेत् तर्हि मानवः तत्र सुखमयः जीवनं यापयति इति धन्यवादः।